जायते तस्य वीराः परिजानन्ति योनिम् मरीचीनाम् पदमिच्छन्ति वेदसः यो देवेभ्यो आदपति यो देवानाम् पुरोहितः ऊर्वो यो देवेभ्यो जातः नमोर्जाय ब्राह्मणे सुषम् ब्राह्मम् जनयन्तः देवा अग्रेतरः ब्रवन् यस्त्वैवम् ब्राह्मणो विद्यात् तस्य देवा असन्वसे ह्रीश्चते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ जातम् इष्टम् मनिषाण अहम् मनिषाण सर्वम् मनिषाण वृणीमहे गादिम् यज्ञाय गादिम् यज्ञपदये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्जम् जिगाद् भेषजम् तन्नो अस्त्वद्विपदे सञ्जदुष्पदे ॐ शान्ति शान्ति शान्तिः विश्वाक्षम् विश्वशम्भुवम् विश्वम् नारायणम् देवमक्षरम् परमम् पदम् विश्वरः परमान् नित्यम् विश्वम् नारायणम् हरिम् विश्वमेवेदम् पुरुषस्तद्विश्वमुपजीवति पदिम् विश्वस्यात्मेश्वरगुम् शाश्वतगुम् शिवमच्युतम् नारायणम् महाज्ञेयम् विश्वात्मानम् परायणम् नारायणः परो नारायणः परः नारायणः परो ब्रह्मात्मम् नारायणः परः नारायणः परो नारायणः परः यच्च किञ्चित् जगत् सर्वम् दृश्यते श्रूयते वा अन्तर्बहिश्च तत्सर्वम् व्याप्य नारायणः स्थितः अनन्तमव्ययम् कविगुम् समुद्रे तम् विश्वशम्भुवम् वर्णकोशकम् प्रतीकाशकम् हृदयम् चाप्यतोमुखम् अतो नित्यापि तस्यान्ते नाद्यामुपरितिष्ठति ज्वालमालाकुलम् वादि विश्वस्यायतनम् महदे